नमः। यस्मरेत् पुण्डरीकाक्षबाह्याभ्यन्तरशुचि पुण्डरीकाक्षः पुनः पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु। स्वस्तिस्तु विनाशाख्या कुलकल्याणविनायकं प्रियासन्धिं त्वं च ब्रुवन्तु नः। शान्ति ब्रह्म शान्ति सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः शनि। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्व। जामिघुं गिरिशं तहते बिभर्तवे शिवां देतां कुर्माहि गुंसीः पुरुषं जगता शिवेन भज गिरिशाच्छा वदामसि जधानः सर्वं जगदयशुं सुमनाय सता यद्यवोचत। देवेभ्यो देवेभ्यो विदधाति।